देवी त्वदावास्यमिदं न किञ्चिद् वस्तु त्वदन्यत् बहुधेव भासि देवासुरासृक्पणरादिरूपा विश्वात्मिके ते सततं नमोऽस्तु। न जन्मते कर्म च देवी लोकक्षेमाय जन्मानि दधासि मातः करोषि कर्माणि च निःस्पृहा त्वं जगद्विधात्रै सततं नमस्ते। तत्त्वत्पदं यत् ध्रुवमारुरुक्षुः पुमान् व्रती निश्चलदेहचित्तः करोति तीव्राणि तपांसि योगी तस्यै नमस्ते जगदम्बिकायै। त्वदाज्ञया वात्यनिलो नलश्च ज्वलत्युदेति द्युमनिश्चषी च निजैर्निजैः कर्मभिरेव सर्वे त्वां पूजयन्ते वरदे नमस्ते। भक्तिर्न वन्ध्या यत एव देवी रागादिरोगाभिभवाद्विमुक्ताः मर्त्यादयस्त्वत्पदमाप्नुवन्ति तस्यै नमस्ते भुवनेशि मातः। सर्वात्मना यो भजते त्वदङ्घ्रिं माया तवामुष्य सुखं ददाति दुःखं च सा त्वद्विमुखस्य देवी मायाधिनाथे सततं नमस्ते। दुःखं न सुखं सुखं च त्वद्विस्मृतिर्दुःखमसह्यभारं सुखं सदा त्वत्स्मरणं महेशी लोकायशं देहि नमो नमस्ते। पतन्तु ते देवि कृपाकटाक्षाः सर्वत्र भद्राणि भवन्तु नित्यं सर्वोऽपि मृत्योरमृतत्वमेतु नश्यन्तु भद्राणि शिवे नमस्ते। नमो नमस्ते अखिलशक्तियुक्ते नमो नमस्ते जगतां विधात्री नमो नमस्ते करुणार्द्रचित्ते नमो नमस्ते सकलार्तिहन्त्री। दुर्गे महालक्ष्मी नमो नमस्ते भद्रे महावाणी नमो नमस्ते कल्याणि मातङ्गी रमे भवानी सर्वस्वरूपे सततं नमस्ते। यत्किञ्चित् अज्ञातवतेह देवी नारायणीयं रचितं मयेदम् अभद्रनाशाय सतां हिताय तव प्रसादाय च नित्यमस्तु।